श्री सरस्वत्यै नमः। अस्माभिः माहेश्वराणि सूत्राणि पठितानि। ऐवुन् ऋल्ऋक् ए ओङ् ऐ औच् हयवरट् ळन् यमङ्गणनं जभये घडधश् जबगडदश् खफचटत चटतौ कपये शससर् हल् इति एतानि माहेश्वराणि सूत्राणि आसन्। तस्मिन् विषये अधिकतया बोधयामि। Give me a second. इदं दृश्यते वा? द्रष्टुं शक्यते किल? माहेश्वराणि सूत्राणि सन्ति। तथा अयं चार्ट् अपि अत्र स्थापितः वर्तते। अस्माभिः यथा पठितं क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ न त थ द ध न प फ ब भ म। बाल्यावस्थायाम् एतत् सर्वं पठितमस्ति। अधुना पाणिनिना कथं स्थापितानि सन्ति एतानि एव अक्षराणि सूत्रेषु तत् पश्यामः, तत् अहम् अवगमयामि। ऐवुन् ऋल्ऋक् ए ओङ् ऐ औच् एते सर्वेपि स्वराः वर्तते। एते सर्वेपि स्वराः। णकार ककार ङ च एतान् विहाय सर्वे अपि स्वराः वर्तन्ते। ततः ह एतान् त्यजतु, हकारं त्यजतु। तत् अनन्तरं य व र तथा ल एते य र ल व एते वर्णाः अन्तस्थाः इति उच्यन्ते। अन्तस्थाः। अस्तु। ततः पाणिनिना किं कृतं? प्रत्येकस्य वर्गस्य पञ्चमाक्षरम् अत्र स्थापितं। ञ म ङ ण न। यदि अत्र पश्यन्ति पञ्चमम् अक्षरं क वर्गस्य अस्ति ङ, तदत्र अस्ति। ञ च वर्गस्य तदपि अत्र अस्ति। ट वर्गस्य मूर्धन्यनकारः अस्ति, अत्र तेन स्थापितः एकस्मिन् एव सूत्रे। ट वर्गस्य न इति पञ्चमाक्षरम् अस्ति, तदपि अत्र स्थापितं। तथा प वर्गस्य म सः अपि अत्र आनीतः। नाम किं? यदा वयं यमङ्गणनम् इति वदामश्चेत् सर्वेपि पञ्चमाक्षरीयवर्णाः अत्र उपस्थाप्यन्ते। वर्णः समान एव, कलर यू कैन मैच हियर। ओके, देन ज भ घ ढ ध इति भवति। ज भ घ ढ ध। अधुना एते सर्वेपि वर्णाः वर्गस्य चतुर्थ अक्षरम् अस्ति। चतुर्थ अक्षरीय वर्णाः घ झ ढ ध and भ। If you see ज भ घ ढ ध एते सर्वेपि एते आगच्छन्ति, एतेषु आगच्छन्ति। वर्गस्य तृतीयाक्षरम् अस्ति जबगडदश् इति उच्यते। ते सर्वेपि तृतीयाक्षराः अत्र सम्मिलिताः भवन्ति। ग अत्र अस्ति, ज अपि अत्र अस्ति, ड अत्र अस्ति, द ब सर्वम् अपि अत्र वर्तते। अधुना वर्गस्य द्वितीयम् अक्षरम् अस्ति ख फ छ ठ थ। पश्यन्तु, ख अस्ति, छ अस्ति, ठ अस्ति, थ अस्ति, फ अस्ति। आर्डर् किञ्चित् तत्र भेदः वर्तते। ख प्रथमं दातव्यः अस्ति अत्र दत्तः, किन्तु तदनन्तरं फ इत्यादिकं दत्तं। तस्य प्रयोजनं मया उक्तं। हार्ड कॉन्सोनेंट्स and soft consonant, he has separated those consonants, that's why. Okay, order changes. च ट त क प वर्गस्य प्रथमम् अक्षरम् क च ट त प। ओके, ततः श ष स तथा ह एते वर्गस्य ऊष्मवर्णाः भवन्ति। यदा यदा अहं प्रत्याहारान् प्रक्षामि तदा तदा अनेन क्रमेण वक्तव्यं। किं?
अच् इति स्वराः। ततः एकः हकारः, चत्वारि अक्षराणि अन्तस्थानि अथवा अन्तस्थाः वर्णाः। ततः वर्गस्य पञ्चमाक्षरं, वर्गस्य चतुर्थाक्षरं, वर्गस्य तृतीयाक्षरं तथा वर्गस्य द्वितीयाक्षरं तथा वर्गस्य प्रथमाक्षरम् अन्ते श ष सः एते ऊष्मवर्णाः। पुनः एकः हकारः तथा वक्तव्यम्। अस्तु, एतत् क्लियर् अस्ति खलु? अधुना पुनः लघुसिद्धान्तं प्रति गच्छामः। अस्तु, यदि प्रश्नाः भवन्ति पृच्छन्तु, निस्सङ्कोचेन प्रष्टव्याः प्रश्नाः। अरे पुनः एतदेव आगतम्। अदृश्यते खलु? अस्तु, अस्माभिः एतानि सर्वाणि सूत्राणि पठितानि। कराना थोडं एकनिमिषम्। एतत् ऐवन् रिल्रिक् एतत् सर्वं पठितं। प्रथमा पङ्क्ति आसीत् इति माहेश्वराणि सूत्राणि अनादिसंज्ञार्थानि। एतस्याः पङ्क्तेः अपि अर्थः अस्माभिः दृष्टः। इति नाम यथा पूर्वम् उक्तानि एतानि 14 सूत्राणि कुतः आगतानि? माहेश्वरात्, नाम महेश्वरात् आगतानि इति कृत्वा माहेश्वराणि इति। समीचीनं। सूत्राणि इत्यस्य उपरि एका टिप्पणी वर्तते। तां टिप्पणीं वयं पठामः। टिप्पणी वर्तते सभेदं सूत्रलक्षणं यथा। सभेदं सूत्रलक्षणम् अत्र उच्यते। सूत्रस्य बहवः भेदाः भवन्ति। ते भेदाः अत्र प्रतिपाद्यन्ते। उच्यते संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम्। षड्विधं सूत्रं भवति। प्रथमः भेदः भवति संज्ञा सूत्र। प्रथमे एव प्रकरणे प्रथमं प्रकरणं संज्ञाप्रकरणम् इति नाम्ना प्रसिद्धम् अस्ति खलु? तत्र संज्ञासूत्रम् इत्युक्ते किम्? यत् सूत्रं संज्ञा प्लस् संज्ञि तयोः सम्बन्धं बोधयति, दर्शयति, तत् सूत्रं वर्तते संज्ञासूत्रं। व्याख्यां लिखन्तु। संज्ञा संज्ञि सम्बन्धबोधकं सूत्रं संज्ञासूत्रम्। संज्ञा संज्ञि सम्बन्धबोधकं सूत्रं संज्ञासूत्रम्। अवगतम्? तथा यथा सूत्रम् आयाति तथा अहं स्पष्टं करिष्यामि। द्वितीयं सूत्रमस्ति परिभाषासूत्रं। परिभाषासूत्रं किं कार्यं करोति? प्रत्येकस्य सूत्रस्य कार्यं भिन्नं भिन्नं। संज्ञासूत्रम् एषा संज्ञा वर्तते, अयं संज्ञी वर्तते इति बोधयति। परिभाषा किं करोति? यत्र यत्र अव्यवस्था भवति तत्र तत्र व्यवस्थां कारयति तत् सूत्रं। नाम किम्? अव्यवस्थायां व्यवस्था आपादकं सूत्रं परिभाषासूत्रम्। पुनः वदामि, अव्यवस्थायां व्यवस्था आपादकं सूत्रं परिभाषासूत्रम्। अथवा अनियमे नियमकारिणी परिभाषा इति अपि उच्यते। प्रीवियस सेंटेंस परिभाषा। अव्यवस्थायां व्यवस्थाजनकत्वम् अथवा आपादकत्वं सूत्रं परिभाषासूत्रम् इति।
द्वितीया अनियमे नियमकारिणी यत्र यत्र अनियमः भवति तत्र तत्र यत् सूत्रं नियमं करोति इदं कर्तव्यं तथा न कर्तव्यम् इति यद् वदति सा परिभाषा वर्तते। अनियमं नियमं कार्य अनियमे नियमकारिणी परिभाषा इति परिभाषायाः व्याख्या। तृतीयं विधिसूत्रं। विधि नाम किं? यत् आदेश आगमाति विधीयते। ओके, आदेशादि विधायकं सूत्रं विधिसूत्रम्। आदेशादि विधायकं सूत्रं विधिसूत्रम्। ठीक, अग्रिमं नियमं नियमसूत्रं। नियमसूत्रे किं भवति? एकः विषय प्रतिपाद्यते, तस्मिन्नेव विषये पुनः समानं सूत्रं किञ्चित् आगच्छति, समानार्थक सूत्रं। तद् प्रसक्तस्य नाम यत् प्राप्तम् अस्ति तस्य पुनर्विधानं येन क्रियते तत् नियमसूत्रम् इति उच्यते। प्रसक्तस्य पुनर्विधानं प्रसक्तस्य पुनर्विधानं हाँ नियमाय कल्पते तन्नियमसूत्रम्। अग्रिमम् अतिदेशसूत्रम्। अतिदेश नाम किम्? स्थानिधर्मः यः वर्तते तस्य स्थानिधर्मस्य आदेशे आपादकं सूत्रं। यदा यदा आयाति सूत्रम् अतिदेश इत्यादिकं यत्र यत्र आगच्छति तत्र तत्र अहम् अस्यां व्याख्यां व्याख्यास्यामि। अस्तु, अन्तिमम् अधिकारसूत्रम्। अधिकारसूत्रं नाम किं? स्वदेशे अर्थबोधशून्यत्वे सति परदेशे हाँ स्वदेशे अर्थबोधशून्यत्वे सति परदेशे अर्थबोधकत्वं सूत्रम् अधिकारसूत्रम्। अस्य किं कार्यम् अस्य इति चेत् अधुना अहम् एकं सूत्रं वदिष्यामि। किञ्चित् सूत्रमस्ति, तस्य कार्यम् अत्र न भवति किन्तु अग्रिमेषु सूत्रेषु तस्य कार्यं भविष्यति। नाम स्वदेशे यदा उच्यते तदा तस्य कार्यं न भवति किन्तु तस्य अधिकार अग्रिमेषु सूत्रेषु आगमिष्यति। तादृशं किञ्चित् सूत्रम् अधिकारसूत्रम् इति उच्यते। अस्तु, एते संज्ञा परिभाषा विधिः नियम अतिदेश अधिकार एते षड्विधं सूत्रलक्षणं वर्तते। एते भेदाः वर्तन्ते सूत्रस्य। सूत्रस्यापि व्याख्या अस्माभिः दृष्टा। अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। एतावता स्पष्टं भवति। अधुना पंक्तिं समापयामः। सूत्राणि अनादि संज्ञार्थानि। अनादि इत्यस्य व्याख्या कृता। अन् नाम अ इ उन्। अ इ उन् एते वस्तुतः वर्णत्रयः। अ इ उ णकारस्य तु इत् संज्ञा अस्ति, तस्य विषये पुनः अग्रिमं सूत्रं वर्तते एव। एतानि यदि नाम प्रदस्यामः चेत् किं नाम अ इ उन् एतस्य चेत् अन्। अन् इति संज्ञा, अन् इति नाम। तथा अन् आदि संज्ञाः क्रियन्ते। तत्र बह्व्यः संज्ञाः
अग्रे करिष्यन्ते. अस्तु. चेत् संज्ञाः तु अभवन्, किन्तु प्रत्येकं सूत्रे तत्र किं किं वर्तते? हलन्त न वर्तते, क वर्तते. तेषां का संज्ञा इति कृत्वा अग्रिमा पङ्क्ति वर्तते, येषाम् अन्त्याः इतः भवन्ति. एतेषां सूत्राणाम् अन्ते विद्यमानाः ये वर्णाः हलन्तवर्णाः सन्ति तेषां का संज्ञा भवति इति चेत् इत् संज्ञा भवति. नकारस्य इत् संज्ञा वर्तते, ककारस्य इत् संज्ञा वर्तते, ङ च ट ळ न म ञ ष श त व य र ल. एतेषां सर्वेषामपि इत् संज्ञा अस्ति. तेषां नाम विशिष्टं नाम वर्तते. किं नाम? इत् इति नाम. अस्तु, इत् संज्ञा कृता. एतावता क्लियर् अस्ति, स्पष्टमस्ति? एतावता एषा पङ्क्ति स्पष्टा खलु? यदि किमपि प्रष्टव्यमस्ति चेत् पृच्छन्तु, अन्यथा अग्रिमं पत्रं प्रति गच्छामः. So can I make a request, sir? If you can quickly explain it in English so that Yes. we know we got it correct. Thank you. Sure. Thank you. So here it was said, iti maheshwarani, iti does maheshwarani. These sutras are known as Maheshwara Sutra. Why? Because they came from Maheshwara. That is first thing. And they are put here for what purpose? What is the purpose of those sutras? So an etc. To create an etc. Saudhnya, we have put nakara, kakara, etc. etc. So that is the meaning of this anadi saudhyarthani. Here artha should be taken as prayojanam. This is the purpose. Why these sutras are there? To make an etc. saudhnyas. An saudhnya, ach saudhnya, right? Khar saudhnya, etc. etc. That is. Esham antyaha, after each sutra, at the end of each sutra, you are finding some letters, some consonants like na, ka. Why they are there? That will be explained in coming sutra. But they are known as it. The nakara, kakara are known. Their name is it. They are called it. Okay. Okay. So it applies to all alphabet letters that have halanta, or is it Here. Okay, over here specifically. So, where you can do it saudhnya, about that we are going to see next sutra. Perfect. Okay. Now, Thank you. yes. Have a look again over here. Ayun, rik, evam. Now, here ha, ya, va, ra. Vastutah te sarvepi व्यञ्जनानि सन्ति. तानि सर्वाणि व्यञ्जनानि एव. किन्तु प्रत्येकं मध्ये किं दृश्यते? अकारः दृश्यते. ह य तत्र अकारः स्थापितः वर्तते. तद्विषये अधुना अत्र उच्यते. हकारादिषु अकारः उच्चारणार्थः. नाम किं? हकार आदिषु ह इति प्रथमं व्यञ्जनं. तदनन्तरं यकारः, वकारः, प्रत्येकं मध्ये किं किम् अस्ति? अकारः अस्ति. स अकारः किमर्थं स्थापितः इति चेत् उच्चारणार्थ. Without a, if we do not put a in ha, ya, va, we cannot pronounce that particular halanta letter. Without vowels, we cannot pronounce any consonant. Okay, somehow that akara or that swara will appear. Okay, that's why whenever you find
ha, ya, va, akara in hakara, yakara, vakara. That akara is there for uchcharanartha, to pronounce that ha, va, etc. That is clear? Hayavarat. अकारः उच्चारणार्थः अस्ति. अस्तु, किन्तु तत्र एकं विशिष्टं सूत्रम् अस्ति, लण्. लण् सूत्रं खलु. तत्र लकारे अपि अकारः वर्तते, सः उच्चारणार्थे अपि वर्तते. तस्य इतोपि एकं प्रयोजनम् अस्ति. तस्य प्रयोजनं किम् उच्यते? लन् मध्ये तु इत् संज्ञकः. लन् इति सूत्रमध्ये यः अकारः वर्तते तस्य अकारस्य अपि इत् संज्ञा भवति. That akara gets a name as it. Okay? किमर्थं? तस्य प्रयोजनम् उरन् रपरः इत्यस्मिन् सूत्रे आगमिष्यति. सन्धिप्रकरणं यदा पठामः तदा अहं पुनः एतस्य उपरि आगमिष्यामि. तत्र स्मारयिष्यामि अहं किमर्थं लण् मध्ये तु इत् संज्ञकः इति उक्तं, तत्र बोधयिष्यामि. एवम् अवगन्तव्यं, प्रत्येकेषु व्यञ्जनेषु अकारः स्थापितः अस्ति. तस्य प्रयोजनं किम्? उच्चारणार्थः, प्रथमं प्रयोजनं सर्वेषां मध्ये. किन्तु लन् इत्यत्र यः अकारः वर्तते सः उच्चारणार्थः तु अस्ति एव, किन्तु तस्य एका नूतना संज्ञा भवति. का संज्ञा? इत् संज्ञा भवति. अस्तु, एतावता क्लियर्? अधुना साक्षात् सूत्रं प्रति गच्छामः. प्रथमं सूत्रं रिपीट् कुर्वन्तु. हलन्त्यम्. हलन्त्यम् इति सूत्रम्. हलन्त्यम्. हलन्त्यम्. हा, हलन्त्यम् इति सूत्रम्. अधुना पश्यन्तु कियत् ह्रस्वं सूत्रं वर्तते, लघुसूत्रं वर्तते. हल् अन्त्यम्. तत्र पदद्वयमेव, हल् अन्त्यम्. अस्तु, हल् इत्युक्ते किम्? व्यञ्जन. हाँ, सर्वाणि व्यञ्जनानि. अधुना हल् प्रत्याहारं बोधयामि. हल् यदा उच्यते तदा ह इति आरभ्य ल इति पर्यन्तं सर्वाणि अपि व्यञ्जनानि स्वीकर्तव्यानि. सर्वाणि व्यञ्जनानि हल् इति कथनेन अत्र उच्यन्ते. अस्तु, ह, य, व, र, ल, यमङ्गणन, जभ, घडध, जबगडद, खप, छठ, त, चट, त, कप, शश, स, ह. अन्तिमं यद्वर्णं वर्तते तस्य इत् संज्ञा वर्तते. तत् न स्वीकर्तव्यं. तस्य किमपि अन्यत् प्रयोजनं वर्तते संज्ञा निर्माणार्थं. यदि तत्र हलन्त र, हलन्त य इत्यादिकं नास्ति चेत् वयम् अवगन्तुं न शक्नुमः कुत्र स्थगनीयं, खलु. Where should we stop, right? To create some pratyahara, actually Panini has put some nakara or hakara or chakara. Either if he doesn't put cha here, we will not understand ach means swara. Correct? That's why he has put particular. Now hal. Now let's all hakara. When he says hal, means we should understand all vyanjana. Okay. Okay. So halantyam, antyam hal iti vastutah sutraarthah. Kintu if you see, there will be, this is called vritti. Before that 1 3 3. Okay, 1 3 3. What is this 1 3 3? 1 actually is first adhyaya. Actually this sutra is taken from which grantha? Now, Ashtadhyayi, Maharshi Panini has written Ashtadhyayi. So this sutra is taken from Ashtadhyayi. Okay. So in Ashtadhyayi there are 8 chapters. So this sutra belongs to first chapter. So now within Ashtadhyayi there will be 8 chapters. Within chapter there will be 4 quarters. Pada, that is called Pada. Okay. Now this sutra belongs to which pada?
तृतीयं Third path. हाँ थर्ड पाद फर्स्ट अध्याय तृतीयं पादं क्लियर् अधुना पुनः तत्र तृतीयः क्रमाङ्कः अस्ति तस्य कः अर्थः सूत्र तस्मिन् पादे तृतीयं सूत्रं किन्तु अष्टाध् अत्र वदतु द्वयोः न प्रथम तु सरस्वती वन्दना आसीत् न तथापि सूत्र तदपि सूत्र न, अधुना लघुसिद्धान्त भिन्न वर्तते अष्टाध्यायी ग्रन्थ भिन्नः वर्तते अष्टाध्याय्यां प्रथमाध्याये तृतीये पादे तृतीयं सूत्रमस्ति इदं तु लघुसिद्धान्तकौमुद्यां प्रथममेव सूत्रं एवमेव किन्तु पृष्टवती। अयं क्रमाङ्कः तु भिन्नः नाम लघुसिद्धान्तकौमुद्याम् इदं प्रथमं सूत्रमस्ति इदं द्वितीयं तथा न स्थाप्यते अयं प्रक्रियाग्रन्थः अत्र यद्यद् आवश्यकं तद् आनेष्यते किमर्थम् आनेष्यते अत्र इत् संज्ञाविषयः जायमानः वर्तते इत् संज्ञाविषयकः संज्ञाप्रकरणम् अस्ति इत् संज्ञा इति उक्तं किन्तु इत् संज्ञा कस्य भवति इति प्रश्नः मनसि आयाति what is called it so now Panini ji is going to talk about it संज्ञा sutra this sutra is it संज्ञा विधायक इदानीम् अवगतम् संज्ञा सूत्रम् अस्ति का संज्ञा करोति इदं सूत्रं प्रथमम् अहं वृत्तिं बोधयामि तद् अनन्तरं पुनः कथम् इत् संज्ञा करोति इति बोधयिष्यामि अस्तु हल् अन्त्यम् इति उच्यते नाम अन्त्यं नाम that which ends with हल् that is called it संज्ञा okay now Vrittikara is making little bit clear what he does उपदेशे यत् अन्त्यं वर्तते हल् तस्य इत् स्यात् इत् संज्ञा स्यात् पुनः उपदेशे अन्त्यं हल् इत् स्यात् अधुना प्रश्नः आयाति प्रश्नः एवं वर्तते सूत्रमध्ये केवल हल् तथा अन्त्यम् इति पदद्वयमेव किन्तु अर्थकरणवेलायां तत्र उपदेशे अन्त्यं हल् इत् स्यात् इति पञ्च पदानि तत्र आगतानि तानि आनीतानि परन्तु कुतः आनीतानि इति प्रश्नः मनसि आयाति यदि सूत्रे केवल पदद्वयम् अस्ति चेत् पञ्चपदं कुतः आनीतानि इति कृत्वा तत्र एकः प्रकारः विद्यते अनुवृत्ति इति एकः विशिष्टः प्रकारः अनुवृत्ति नाम किं यत् पूर्वस्मिन् सूत्रेषु यद् उक्तः विषयः आसीत् तं विषयं पुनः यदि तस्य आवश्यकता अस्ति चेत् अग्रिमेषु सूत्रेषु आनेतव्यः तस्य नाम अनुवृत्तिः क्रियते उदाहरणं वदामि गुलाब जामुन्स् वर्तते खलु I will say give this gulab jamuns to Ram gives to Krishna Balarama etc now while saying this I am not going to use give gulab jamuns to Rama give gulab jamuns to Krishna give gulab jamuns to someone I will just say give to Rama to Lakshmana to Bharata to Shatrugna means what you have to understand gulab jamun pada is included gulab jamun pada is included in that sentence right in each sentence give this gulab jamun to Rama laterly I am not going to use gulab jamun I will just say to Lakshmana to Bharata to Shatrugna means what gulab jamun pada is anuvrittya avagatam it should be taken by anuvritti that is the meaning now what happens these padas are here right how did they come so Panini ji says sutra madhye adrushtam padam यत् अदृष्टं वर्तते न दृश्यते सूत्र मध्ये एतानि पदानि उपदेशे इति पदं न दृश्यते इत् पदं न दृश्यते स्यात् इति पदमपि न दृश्यते चेत् किम् उच्यते सूत्रान्तरात्
from another sutra anuvartaniyam. It should be taken from another sutra and it should continue in another sutra, right? So now upadeshe is taken from some another sutra, it padam is taken from some another sutra, and syat also comes from anuvritti. That's how this should be understood. Okay, now upadesha was first word. What does upadesha means? Acharya says upadesha adyocharanam. Adya ucharanam is called upadesha. Okay, what was said firstly by Paniniji, Katyayani and Patanjali ji, that is called upadesha. So now let's see the tippani. Upadesha tippani 3. Panini Katyayana Patanjali Kartrukam Prathama Ucharanam Upadesham iti. So whatever they have spoken, so that might be some sutras, Ayun, Rilrik, that is come from Maheshwara, so that is also called Upadesha, their Upadesha. Whatever is written by Paniniji, all the Ashtadhyayi, all sutras, they are called Upadesha. Whatever they discuss about Dhatu, Dhatu part we have seen, Sutra, whatever they discuss Sutra, all 4,000 sutras, Gana. So now regarding this, again he is explaining Kechittu Upadesha Padartham Ityahu Dhatu, Sutra, Gana, Unadi, Vachyalinganuशासनम Agama Pratyayadesha Upadesha Prakirtitaha. Dhatu, I had explaining yesterday, I was explaining that Paniniji has written Dhatu Patha. So all these Dhatus will be considered as Upadesha. All the sutras will be considered as Upadesha. Gana, there will be some Gana Patha. All Ganas or Gana Patha is considered as Upadesha. Vachyalinganuशासनम, again, Linga, wherever he discuss about Linga, that all these words will be known as Upadesha. Plus Agama, he will explain about it Agama, Nut Agama, Ityadikam. Adesha, he will say Vriddhiradecha, Guna Adesha, Dirghadesha. Those all these things are called Upadesha. Okay, is that clear? Okay, now come back to this. Whenever you find such kind of Upadesha, for example, let's take the example of Ayun. It is said by, or it is came from Bhagwan Shiva, that is their Prathama Ucharanam iti kritva tat Upadeshah asti iti manyantu. Upadesha. Ayun iti Upadeshah vartate. Ayun ityasmin ante yad bhavati. Ayun ityatra ante kim varna asti? Ayun ityatra No. अन्त्य अस्ति न, सः हल् वर्तते, हल् नाम व्यञ्जनम् अस्ति. उपदेशे अन्त्यं हल् यः वर्तते तस्य का संज्ञा भवति? इत् स्यात्, तस्य इत् संज्ञा स्यात् इति अर्थः. सूत्रार्थः स्पष्टः. उपदेश अवस्थायाम् अन्त्य विद्यमानस्य हल् वर्णस्य इत् संज्ञा भवति. तथा सर्वत्र अवगन्तव्यम्, सर्वेषु सूत्रेषु तथा अवगन्तव्यम्. ऐवुन् ऋल्रिक्, ऋल्रिक् इत्यत्र अन्ते कः वर्तते? क, तस्यापि इत् संज्ञा भवति. ऐवुन् ऋल्रिक् ए ओङ्, ए ओङ् इत्यत्र ङ् इत्यस्य अयमपि उपदेशस्य अन्ते वर्तते. अन्ते अस्ति पुनः हल् वर्तते इति कृत्वा तस्य पुनः इत् संज्ञा. अस्तु, उपदेशे अन्त्यं हल् यद् वर्तते तस्य इत् संज्ञा भवति. अधुना संज्ञासूत्रम् इति मया उक्तम् आसीत्. संज्ञा संज्ञी सम्बन्धबोधकम्. अधुना संज्ञा किं, का संज्ञा वर्तते?
इत् इति संज्ञा अस्ति, अवगम्यते खलु? आम् आम् हा, इत् इति संज्ञा अस्ति। इत् संज्ञायाः संज्ञी कः? हलन्तवर्णः हलन्तवर्णः, पुनः तया संज्ञया अन्येपि गृह्यन्ते। अस्तु, संज्ञा तथा संज्ञी तयोः सम्बन्धं यद् बोधयति तत् सूत्रं वर्तते संज्ञासूत्रम्। एतावता क्लियर् अस्ति? आम् आम् अस्तु, एकवारं पुनः वर्ततु महोदय। हा। इति बहु सुन्दरमस्ति, किन्तु अवगमने अहम् क्लेशस्तु इदानीं स्यात् पाणिनिमहर्षिणा। पूर्णं न अवगतवती। पूर्णं न हा, अस्तु, पुनः सूत्रार्थं वदिष्यामि। मन्ये एकमेव सूत्रम् संज्ञा अद्य तथा अलं संज्ञी। भविष्यति। न अस्तु, संज्ञा तथा संज्ञी। हा हा हा, इति तद्विषये बहु वदामि वा? सुन्दरमस्ति। हा, संज्ञा तथा संज्ञी अस्तु, एवं। अन्यद् वदामि। एकः बालकः कुत्रचित् जातः, तस्य अधुना संज्ञा नास्ति, किन्तु पितरौ एकं नाम स्थापितवन्तः। लेट्स् कन्सिडर् राम। नाम राम इति संज्ञा वर्तते। तस्य संज्ञायाः संज्ञी कः? सः मनुष्यः, सः बालः। नाम एकः बालः, सः संज्ञी अस्ति, तस्य नाम संज्ञा। तत् यद् बोधयति तस्य संज्ञासूत्रम्। अधुना हलन्त्यम् इत्यत्र उपदेशे अन्त्यं यद् वर्णमस्ति तस्य इत् संज्ञा वर्तते। इत् इति संज्ञा अस्ति, नाम अस्ति, तस्य संज्ञी कः? यः उपदेशस्य अन्ते विद्यमानः अस्ति। ऐ उन् इत्यत्र नकारः इति संज्ञी वर्तते। तस्य संज्ञा का? इत् संज्ञा। अस्तु, अवगतम्। पुनः सूत्रं बोधयामि पुनः एकवारम्। उपदेशे नाम पाणिनिना यदुक्तमस्ति, वार्तिककारैः यदुक्तमस्ति, तथा भाष्यकार पतञ्जलिः यदुक्तमस्ति, भगवान् शिवेन यदुक्तमस्ति, तत्सर्वम् उपदेश इति कथ्यते। सर्वं यद्यत् कथितमस्ति तत्सर्वम् उपदेश इति वक्तव्यम्। अस्तु, तेषाम् अन्ते यदि व्यञ्जनं लभते तस्य व्यञ्जनस्य सर्वदा का संज्ञा कर्तव्या? इत् संज्ञा कर्तव्या। अस्तु, अस्तु, उपदेशशब्दः स्पष्टः नासीत् इति कृत्वा तैः उक्तम् उपदेशः आद्य उच्चारणम्। आद्य उच्चारणं किं किम् अस्ति? तत् पङ्क्तौ दत्तम् एव धातु सूत्र तत्सर्वं किम् अस्ति? उपदेश इति अस्ति। अस्तु, किन्तु भवद्भिः उपदेशे ईत् स्यात् इति एतानि पदानि कुतः आनीतानि? तस्य कृते व्याख्यायते सूत्रेषु, नाम सूत्रेषु, बहुवेषु सूत्रेषु अथवा एतस्मिन् सूत्रे यद् अदृष्टं पदं वर्तते, यत् पूर्वं न दृष्टम्, उपदेशपूर्वम् अस्माभिः न दृष्टम्, इत् इति पदं पूर्वं न दृष्टं चेत् तत् कुतः आनीतं चेत् सूत्रान्तरात् अनुवर्तनीयं सर्वत्र। तत् गतसूत्रेषु सः विषयः चर्चमानः आसीत्, सः गतसूत्रात् आनेतव्यः इति अर्थः। एतावता प्रथमं सूत्रं स्पष्टं स्यात्। अस्तु, निमेषे मीटिङ्ग् एण्ड् भविष्यति। अत्र पुनः चिन्तनं कुर्वन्तु। अग्रिमेषु कक्षासु इदं प्रकारणं समाप्तिं यास्यति अग्रिमे सप्ताहे। अस्तु, पूर्णमदः कुरु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। अहं व्यवस्थां करिष्यामि, यथा 1 घण्टा पूर्ण रेकार्डिङ्ग् कर्तुं शक्नुमः तथा व्यवस्थाम् अहम् अग्रिमे सप्ताहे करिष्यामि। धन्यवाद महोदय। धन्यवादः महोदय।